अस्या उपशृणोमि वाचं महीं देवी विष्णुपत्नी मयूर्या प्रतीचे मे नागं हविषा यजामः वेदा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छृणुते श्रवयिष्यमाना पुण्यग्श्लोकं यजमानाय गृह्णवति गृह्णाहि कृतवती सवितराधिपत्ये वयस्वतिरन्तिरासानो अस्तु ध्रुवदिशां विष्णुपत्यहोरा शेषाना सहसोऽयमनोता बृहस्पतिर्मातरिष्वोतवायुः सन्धुवानावाता अभिनो गृह्णन्तु इष्टं वो दिवो धरुणपृथिव्या अस्येषाना जगतो विष्णुपत्नी सन्नो मित्रः संवरुणः तन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः तन्नो मित्रस्य वरुणः सन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश वृतमवादिश सत्यमवादिश तन्मामावेद वैश्वदेवी वाचमुच्चासकं शिवामदस्तां जुष्टां देवेभ्यः सर्वमेभ्यो सर्व पृथिवी सर्वविश्वमिदं जगत् सर्वचन्द्रस्य सूर्यस्य सर्व ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तरणं मे प्रजा एव सूनां भूयादुपस्तरणमः प्रजा एव सूनां भूयासं प्राणापानौ मृत्योर्मापादं प्राणापानौ मामाहादिष्टं मधुमदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदे देवेभ्यो वादमुद्यादकं स्वश्रोषे मनुष्येभ्यस्तं देवा अवन्तु शोभाये पितरो
गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातु भेषजम् सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः किन्नो वातः पवताम् मातरिष्वादन्नस्तवतु सूर्यः महानि सम्भवन्तु नः सकौरात्रे प्रतिधीयता वर्षाणो व्यच्यधुसमदित्य उदेतु नः शिवानः सन्तमा भव सुमृडीका सरस्वती वादेव्यो वधन्द्रजी क्रीडायैवास्तशिवास्तु मत्वा तुमन्तो भूयात्मभावास्तो भेत्स्मत्यवाक्कस्य भूयात् योऽस्मात् द्वेष्टियं च भयं विस्मः प्रतिष्ठादे प्रतिष्ठावन्तो भूयात् समा प्रतिष्ठाया विक्मज्ञ प्रतिष्ठस्व भूयात् योऽस्मात् द्वेष्टयं च भयं विस्मः वातवाहि भेषजं विवादवाहि यद्रपः सगं विश्ववेशज देवानां दूतयसे वाविमौ वातौ वात आसिन्ध रापरावतः रक्षं मे अन्य आवातु परा न्योवातु यद्रपः यददो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषज संवोर्मयो भूर्नहृदय प्रण आयोगं विदारिषत् इन्द्रस्य गृहोऽसितं त्वा प्रपद्ये सघुस्वास्वः साहाय्यं मे अस्ति तेन भो प्रपद्ये भुवः प्रपद्ये सुभः प्रपद्ये भूर्भुवः सुभः प्रपद्ये भायं प्रपद्ये नार्तां देवतां प्रपद्ये स्मानमाघनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं अभुर्वन्तरं बृहदग्नय पर्वताश्चयया वाजस्वत्य स्वस्तिमान् त्वया स्वस्य स्वस्तिमानसानि प्राणापानौ मृत्योर्मापातं प्राणापानौ मामहादिष्टं मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयेन्द्रियं दधातु मयि मेधा मयि प्रजा
षट्कविरस्मिन् सौभगभिः तन्नो मित्रो वरुणो मामहन्त मदिते सिन्धु पृथिवी उत द्यौः क्षेत्रा भुवधो देशधामृध सखा कया सचेष्टया वृता अस्त्वा सत्यो मदाना मघो मत्सदन्दसः दृढाचिदारुजे वसो अभेषु नः सखीनामभिदाजरुद्ॄणाम् शतं भवस्योतिभिः वयस्तु पर्णा उपजधरेन्द्रं प्रजमेधारजयो नादमानाः अपद्धान्तमोर्नुहि गोधिचक्षर्ममध्यस्वान् निधयेव बद्धान् सन्नो देवीरभीष्टय आपो भवन्तु वेदये संयोरभ्यस्तवन्तु नः ईशानवाद्यानां क्षयन्ते सर्षणेन अपोयातानि भेषज सुमित्रा न आपवोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च वयं विस्मः आपोजिष्ठामयो भुवस्तानभोर्जेदधातना महेरणाय चक्षसे यो वस्यवदमोरधत्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमभोजस्य क्षय यजिन्वथा आपो जनयथा जनः निमिषान्तग्निनसान्तसविषा तासु जगं समयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं सुचगं समयतु योऽस्यान्तदधित्येन शान्तसविषा तासु जगं समयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्योऽस्यान्तिर्दिशस्या शान्तिरवान्तरदिशा शान्तिरग्निस्शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिराभस्यान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौस्शान्तिरजसा तिरस्वस्यान्तिपुरुषस्य तिर्ब्रह्मसा तिर्ब्राह्मणस्शान्तिरेव शान्तिर्मे अस्तु शान्तिः तयागं शान्त्या द्विपदे चतुष्पदे शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्री चक्रे चतुर्दशतमो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मस्यैतानिमो
तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चेतानि शेषो उदायुषा स्वायुषो दोषधेनागं रसेनोत्पर्जन्यस्य सुष्मे नोदस्थाममृतागम् अनु तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतं शृणवाम शरदः शतं ब्रभ्रवाम शरदः शतमजेदास्याम शरदः शतं सूर्यं दृशे य उदगां महतो नमः विभ्राजमानस्य शरीरस्य मध्या सूर्यो विपश्यन् मनसा पुनातु ब्रह्मणश्च तन्यसि ब्रह्मण आनेस्थ ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा महे धारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवीगं सदेवां यदहं वेद तदहं धारयामि मामद्वेदोऽधिविश्वसते मेधामनीषे मामिषदागं समेति भूतस्य भव्यस्यावरुद्धे सर्वमायुरयानि सर्वमायुरयानि अभिर्गेर्भिर्यदतो नमो नमाप्यायय हरिभो वर्धमानः यदा स्तोत्रभ्यो महिगोत्रारुदादिभो यष्टपाद अददेस्यामा ब्रह्म प्रवतिष्मतन्नो आहासेत् ॐ शान्ति शान्तिः शिक्षां व्याख्यास्यामः वर्णस्वरः मात्र बल सावसन्तानः इत्युक्तशिक्षाध्यायः सह नौ यशः सहनौ ब्रह्मवर्चसा अदादस्संहिता उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधि प्रजमध्यात्मम् तामहासगंहिता इत्याचक्षते अदादिलोकम् पृथिवी पूर्वरूपम् योरोत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यधिलोकम् अदादिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अदादिविद्या आचार्यः पूर्व
अन्तेवास्त्युत्तररूपम् विद्यासन्धिः प्रवचनगुंसन्धानम् इत्यधिविद्या अदाधिप्रजा माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुंसन्धानम् इत्यधिप्रजा अदाध्यात्मम् अधराहनः पूर्वरूपम् उत्तरागणरुत्तररूपम् वाक्सन्धिः युग्वादन्धानम् इत्यध्यात्मा इति महासगुंहिताः य एवमेता महासगुंहिता व्याख्याता वेदा सन्ध्येयते प्रजया पशुभिः ब्रह्मवर्चसेनाद्येन सुवर्गेण लोकेन यच्छन्दसा ऋषभो विश्वरूपः छन्दोभ्याध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विदर्शनम् जिह्वा मे मधुमत्तमा कर्णाभ्याम् भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहं देवि तन्माना कुर्वाणातीरमात्मनः वासागंसि मम गावश्च अन्नपाने च सर्वदा ततो मे सृजमावह सोमजां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा यशो दिनेशानि स्वाहा श्रेयान् वस्य सोसानि स्वाहा तन्द्वावघ प्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं त्वयि मृजे स्वाहा यदा प्रवतायन्ति यथा मासा अहर्जर एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा दिवेशोऽधि प्रमावाय प्रमाभज्य स्वाम् भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः तासामस्मेतां चतुर्थीम् महाचमस्य प्रवेदयते महयति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षम् सुमरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगंषि महीयन्ते भूरिति वारुतः भुव इति सामानि सुभरति यजोगं
ब्रह्मा ब्रह्मणा वाव सर्वे वेदामहीयन्ते भूरिति मे प्राणः भुव इत्यपानः भुवरिति व्यानः मह इत्यन्नो अन्नेन वाव सर्वे प्राणामहीयन्ते आवायेता चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्मा सर्वेऽस्मै देव बलिमावहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन् अयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इव बलं पते येन्द्रयोनिः यत्र सौके शान्तो विवर्तते व्यवोत्रवीर्यकपाले भूरित्यग्नौ प्रतिष्ठते भुव इति भायो सुवरित्यादित्ये मह इति ब्रह्मणे आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमर्थममृतम् इति प्राचीन योग्योपास्त्वा पृथिव्यन्तरिक्षं योजितोवान्तरधिशाम् अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूत अदाध्यात्मा प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनो वाक्वग चर्ममागुं सग्स्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचतु पाङ्क्तं वा इदगुं सर्वम् पान्तेनैव पान्तग्रस्पृणोतीति ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावये त्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सगुंसन्ति ओमित्यध्वर्यं प्रतिघरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौते ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय
प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च आदिदयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजादस्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधेतरः तवैति तवो नित्यं पुरुषष्ठिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्धितवस्ताद्धितापः अहं वृक्षस्य रेरिव कीर्तिपुष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगं समर्चसं सुमेधा अमृतोक्षितः इति त्रिसङ्गोर्वेदानुवचन वेदमनोच्याचार्योङ्क्ते वासिनमनुषास्ते सत्यं वद धर्मं चर स्वाध्याय न प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्त्वं माप्यवच्छेत् सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भक्तेन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् पितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मश्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया धेयम् अश्रद्धया देयम् क्रिया धेयम् क्रिया देयम् क्रिया धेयम् संविदा देयम् अदयति ते कर्म विकित्सा वा वृत्त विकित्सा वा स्यात् एतत्र ब्राह्मणाः संहर्षिणः युक्तायुक्ताः अलोक्षधर्मकामास्युः यदा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अदाव्याख्यातेषु एतत्र ब्राह्मणाः संहर्षिणः युक्तायुक्ताः अलोक्षधर्मकामास्युः यदा तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः
यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश मृतमवादिश सत्यमवादिश तन्मामावीद तद्वक्तारमावीत आविर्मा आवीत वक्तारम् ॐ शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽस्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चिते ते तस्माद्वायेतस्मादात्मनाक सत्सम्बुधः आकाशात् वायुः वायोरग्निः अग्निरापः अव्यपृथिवी पृथिव्या ओषधयः ओषधीव्योऽन्नम् अन्नात् पुरुषः समायेष पुरुष नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नात् वै प्रजा प्रजायन्ते याकाश्च पृथिवीकश्रिताः अथो अन्नेनैव जीवन्ति अथैनदभियन्त्यं ततः अन्नगं विभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेनवाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगं विभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्येन वर्धन्ते अद्यते कृतभूतानि तस्मादन्नं तदुच्यत इति तस्माद्वाये तस्मादन्नरसमयात् अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता
पुरुषमिधः तस्य प्राणये वसिरः व्यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवानुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुधमुच्यते सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शरीर आत्मा पूर्वस्य तस्मात् वाये तस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः सवायेष पुरुषविद एव तस्य पुरुषविधता अन्वयं पुरुषमिदः तस्य यजुरेव शिरः ऋग्दक्षिणपक्षः सामोत्तरपक्षः आदेश आत्मा अदर्वाङ्गिरदपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర
వచ్చిన ఇవల జవులు నీకు నేలే వెంకటపతి సబరనికి మోవి సవి కంటేనా ఇవల జవులు నీకు నేలే వెంకటపతి సబరనికి మోవి సవి కంటేనా గంధము పూసే వేళ కమ్మని వీణ ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేళ కమ్మని మీనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ